Start. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। श्रीमद् भगवद गीता 108 श्लोकास। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद् भगवद गीता अथ प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच 1.1 श्लोक। धर्मक्षेत्रे गुरुक्षेत्रे समवेदायुयुत्सवः। मामका पाण्डवाश्चैव किम् अकुर्वत सञ्जय। 2.7 श्लोक। कार्पण्यदोषो भगतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयःस्यान्निशितं ब्रूहि तन्मे। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। श्रीभगवानुवाच 2.11 श्लोक। अशोच्यानन्वशोचस्त्वं प्रज्ञावादं च भाषसे। कदासु न गदासुं च नानुशोसन्ति पण्डिताः। 2.12 श्लोक। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयम् अतः परम्। 2.13 श्लोक। देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। 2.14 श्लोक। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमपायिनो नित्याः सांस्कृतिक्षस्व भारत। 2.20 श्लोक। न जायते म्रियते वा गतासिन् नायं भूत्वा पविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। 2.22 श्लोक। वासांसि जीर्णानि यदा विहाय नवानि गृह्णाति नरोपराणि तदा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। 2.23 श्लोक। नैनं सिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। 2.27 श्लोक। जातस्य हृत्वा मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोषितुमर्हसि। 2.30 श्लोक। देहि नित्यम् अवध्यो अयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुम् अर्हसि। 2.40 श्लोक। नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। 2.44 श्लोक। भोगैश्वर्य प्रसक्तानां दयापहृत चेतसां व्यवसायात्मिका बुद्धिः समादो न विधीयते। 2.45 श्लोक। त्रैगुण्य विषया वेदा निस्त्रैगुण्य भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। 2.46 श्लोक। यावानर्ध उदपाने सर्वर्थः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। 2.47 श्लोक। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मा फलहेतुर्भूः मा ते संगोऽस्त्व कर्मणि। 2.48 श्लोक। योगस्थः कुरु कर्माणि संगतत्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। 2.54 श्लोक।
अर्जुनुवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधिः किं प्रभासेत किमासीता व्रजेत किम् 2.55 श्लोक प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञस्तदोच्यते 2.59 श्लोक विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसो अप्यस्य परं दृष्ट्वा निवर्तते 2.62 श्लोक ध्यायतो विषयान् पुंसः संगस्तेषु उपजायते संगत् संजायते कामः कामत् क्रोधो अभिजायते 2.63 श्लोक क्रोधद्भवति सम्मोहः सम्मोहत् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति 2.64 श्लोक रागद्वेष विमुक्तेस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्येः विधेयात्मा प्रसादमधिगच्छति 2.69 श्लोक यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निसा पश्यतो मुनेः 3.9 श्लोक यज्ञद्धात् कर्मणो अन्यत्र लोको अयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर 3.13 श्लोक यज्ञशिष्टासिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्यात्मकारणात् 3.14 श्लोक अन्नद्भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः 3.21 श्लोक यत् यत् आचरति श्रेष्ठः तद्धद्देवतरो जनः स यत् प्रमाणं कुरुते लोकास्तदनुवर्तते 3.27 श्लोक प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते 3.37 श्लोक श्री भगवान् उवाच काम एष क्रोध एष रजोगुण समुद्भवः महासनो महापाप्मा विज्जेनमिह वैरिणम् 4.1 श्लोक श्री भगवान् उवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे अब्रवीत् 4.2 श्लोक एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालनेह महता योगो नष्टः परन्दभ 4.3 श्लोक स एवायं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तो असि मे सखा चेति लगस्यं चेतत् उत्तमम् 4.6 श्लोक अजो अभिषन् अभ्यात्मा भूतानाम् ईश्वरो अभिषन् प्रकृतिं सामधिष्ठाय सम्भवां यात्ममायया 4.7 श्लोक यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् 4.8 श्लोक परित्राणाय साधूनां विनाशाय चतुष्कृता धर्म संस्थापनार्थाय संभवामि युगे युगे 4.9 श्लोक जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्वक्त्वा देहं पुनर्जन्म नैति मां वेदिषो अर्जुन 4.10 श्लोक वीदाराः भयक्रोध मन्मया माम् उपाश्रिताः बहवो ज्ञान तपसा भूतां मद्भावम् आगताः 4.11 श्लोक ये यदा मम प्रपद्यन्ते तदैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः 4.13 श्लोक चादुर्रण्यं मया सृष्टं गुणकर्म विभाकशः दश्य कर्तारम् अभिमां वित्य कर्तारम् अव्ययम् 4.34 श्लोक तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिना सत्त्वदर्शिनः 5.18 श्लोक विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि सुनिचैव स्वपाके च पंडिताः समदर्शिनः 5.22 श्लोक
ये हि संस्पर्शजा भोगा दुःखयेन य एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः 5.29 श्लोक भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति 6.1 श्लोक श्रीभगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः 6.17 श्लोक युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः 6.41 श्लोक प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो अभिजायते 6.47 श्लोक योगिनामपि सर्वेषां मद्गते आन्तरात्मना श्रद्धावान् भजते ये मां समे युक्ततमो मतः 7.1 श्लोक श्रीभगवान् उवाच मय्यासक्तमनः पार्थ योगम् युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु 7.3 श्लोक मनुष्याणां सहस्रेषु कच्चित् यतति सिद्धये यततामपि सिद्धानां कच्चिन्मां वेत्ति तत्त्वतः 7.4 श्लोक भूमिरापो नलो वायुः कम्मनो बुद्धिरेव च अहंकार इति यमे भिन्ना प्रकृतिरष्टदाः 7.5 श्लोक अपरेयमितस्वन्यां प्रकृतिं सिद्धिमे परां जीवभूता महाबाहो ययेदं ध्यायते जगत् 7.7 श्लोक मत्तः परतरं नान्यत् किञ्चिदस्ति धनुञ्जया मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव 7.14 श्लोक दैविहेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते 7.15 श्लोक न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापाहृतज्ञानाः आसुरं भावमाश्रिताः 7.19 श्लोक बहूनां जन्मनामन्ते ज्ञानावान् मां प्रपद्यते वासुदेवः सर्वमिति समाहात्मा सुदुर्लभः 7.23 श्लोक अन्तवत्तु फलं तेषां तद्भवत्तल्यमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि 7.25 श्लोक नाहं प्रकाश सर्वस्य लोकमाया समावृतः मूढो अयं नाभिजानाति लोको मामजमव्ययम् 7.28 श्लोक येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोह निर्मुक्ताः भजन्ते मां दृढाव्रताः 8.5 श्लोक अन्तकाले च मामेव स्मरन् मुक्ता कलेवरं यः प्रयाति समन्याति नान्यस्य संशयः 8.7 श्लोक तस्मात् सर्वेषु कालेषु मामानुस्मर युध्य च मय्यर्पिता मनोबुद्धिः मामे वैश्यस्य संशयः 8.14 श्लोक अनन्यचेता सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः 8.15 श्लोक मामुपेत्ये पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परां गताः 8.16 श्लोक आब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्ये तु कौन्तेय पुनर्जन्म न विद्यते 8.28 श्लोक वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् 9.2 श्लोक राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् 9.4 श्लोक मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः 9.10 श्लोक मया अध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते 9.11 श्लोक
अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम् 9.12 श्लोक मोगाश मोगकर्माणः मोगज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः వెంకట్ మాతాజీ చదవండి మాతాజీ. महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यो मनसः ज्ञात्वा भूतादिमव्ययम् 9.14 श्लोक सततं कीर्तयन्तो मां यतन्तच्च दृढव्रताः नमस्यन्तच्च मां भक्त्या नित्ययुक्ता उपासते 9.22 श्लोक अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहम् 9.25 श्लोक यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनो अपि माम् 9.26 श्लोक पत्रं पुष्पं फलं तोयं यो मे भक्ता प्रयच्छति तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः 9.27 श्लोक यत्करोषि यदस्नासि यज्ञजोषि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् 9.29 श्लोक समोहं सर्वभूतेषु न मे द्वेष्यो अस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् 9.30 श्लोक अपि चेत् सुदाचारो भजते मामन्यभाक् साधुरेवा सदमन्तव्यः समग्रव्यसितोऽसि सः 9.32 श्लोक मां हि पार्था व्यपाश्रित्य ये अपि अस्यु पापयोनयः स्त्रियो वैश्यास्तदा शूद्राः तेऽपि यान्ति पराङ्गतिम् 9.34 श्लोक मन्ममाभव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि यक्तैर्वम् आत्मानां मत्परायणः 10.8 श्लोक अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः 10.9 श्लोक मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च 10.10 श्लोक तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते 10.11 श्लोक तेषामेवानुकम्पार्थम् अहमज्ञानचं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वत 10.12 श्लोक अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् 10.13 श्लोक आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे 10.14 श्लोक सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः 11.54 श्लोक भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप 11.55 श्लोक मत्कर्म कृन्मत्परमो मद्भक्तसङ्गवर्जितः निर्वैर्व सर्वभूतेषु यः स मामेति पाण्डव 12.5 श्लोक केशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते
12.8 శ్లోక మయ్యేన మన అతస్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః 12.9 శ్లోక అత చిత్తం సమాదాతుం శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ 12.10 శ్లోక అభ్యాసేభ్యాస సమర్థో అసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి 14.4 శ్లోక సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోనిః అహం బీజ ప్రదప్పిత 14.26 శ్లోక మాం చ యో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే 14.27 శ్లోక బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖైస్యైకాంతికస్య చ 15.5 శ్లోక నిర్మాణమోహాజిత సంగదోషాః ఆధ్యాత్మనిత్యా వినివృత్తకామాః ద్వంద్వైర్విముక్తా సుఖదుఃఖ సంజ్ఞైః గచ్చన్త్యమూఢాః పదమవ్యయం తత్ 15.6 శ్లోక న తద్భాసయతే సూర్యః న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామా పరమం మమ 15.7 శ్లోక మమైవాంసో జీవలోకే జీవభూతః సనాతనః మనస్సష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి 15.15 శ్లోక సర్వస్య చాహం హృది సన్నివిష్టః మత్తస్మృతి జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యః వేదాంతకృద్వేద విదేవ చాహం 9.19 శ్లోక యో మామేవం అసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిత్ భజతి మాం సర్వభావేన భారత 16.21 శ్లోక త్రివిధం నరకస్యేదం ద్వారం నాశనం ఆత్మనః కామక్రోధస్తథా లోభస్ తస్మాత్ త్రయం త్యజేత్ 18.42 శ్లోక శమోతమస్తవ శౌషం శాంతిరాజవమేవ చ జ్ఞానం విజ్ఞానం ఆస్తిక్యం బ్రహ్మకర్మ స్వభావజం 18.54 శ్లోక బ్రహ్మభూత ప్రసన్నాత్మా న శోచతి న కాంక్షతి సమః సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం 18.55 శ్లోక భక్త్యా మాం అభిజానాతి యావాన్ యస్సాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశదేదత్తనంతరం 18.58 శ్లోక మచ్చిత్తః సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి అదసే త్వం అహంకారాన్ న శ్రోష్యసి వినక్ష్యసి 18.61 శ్లోక ఈశ్వరః సర్వభూతానాం కృత్తేషేర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా 18.66 శ్లోక సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వభావేభ్యో మోక్షయిష్యామి మా శుచః 18.68 శ్లోక యయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మాం ఏ వైష్యతి సంశయః 18.69 శ్లోక దశదస్మాత్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః పవితా న చ మే తస్మాత్ అన్య ప్రియతరో భువి 18.78 శ్లోక యత్ర యోగేశ్వరః కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిర్ ధ్రువనీతిర్ మతిర్మమ ఓం దత్సత్తిది శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీకృష్ణార్జున సంవాదే మోక్ష సన్యాస యోగో నామ
अष्टादशोऽध्यायः सम्पूर्णम्। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे।